एकादश स्कंदः अथ षड्विंशोऽध्यायः 26th chapter रागं माण्डु। श्रीभगवानुवाच मल्लक्षणमिमं कायं लब्ध्वा मद्धर्म आस्थितः आनन्दं परमात्मानम् आत्मस्थं समुपैति मां गुणमय्या जीवयोन्या विमुक्तः ज्ञाननिष्ठया गुणेषु माया मात्रेषु दृश्यमानेषु अवस्तुतः वर्तमानोऽपि न पुमान् युज्यते वस्तुभिर्गुणैः सङ्गं न कुर्याद सतां शिष्णोदरतृपां क्वचित् तस्यानुरागस्तमस्यन्धे पतत्यन्तानुगन्धवत् ऐलः सम्राडिमां गाथाम् अगायत बृहच्छ्रवाः ऊर्वशी विरहान्मुह्यन् निर्विण्ण शोक संयमे त्यक्त्वात्मानं मृदन्तीं नग्न उन्मत्तवन् नृपः विलपन्नन्वगाजाये घोरे तिष्ठेति विक्लवः कामान् तृप्तोऽनुजुषन् क्षुल्लकान् दर्शयामिनीः न वेदयान्तीर्या न आयान्तीः पूर्वश्या कृष्णचेतनः ऐल उवाच अहो मे मोहविस्तारः कामकष्मलचेतसः देव्या गृहीतकण्ठस्य नायुकण्ठा इमे स्मृताः नाहं वेदाभिनिर्मुक्तः सूर्यो वाभ्युदितो मुया मुषितो वर्षपूगानां पताः निगतान्युत अहो मे आत्मसम्मोहः येनात्मा योषितं कृतः क्रीडामृगः चक्रवर्ती नरदेव शिखामणिः सपरिच्छदमात्मानं हित्वा तृणमिवेश्वरं यान्तीं श्रियं जान्वगमं नग्न उन्मत्तवद्रुदन् कुतस्तस्यानुभावः स्यात् तेज ईशत्वमेव वा योन्वगच्छन् स्त्रियं यान्तीं खरवत्पादताडितः किं विद्यया किं तपसा किं त्यागेन श्रुतेन वा किं विविक्तेन मौनेन सेवयस्य मनोहृतं स्वार्थस्य कोविदं धिङ्मां मूर्खं पण्डितमानिनं योऽहमीश्वरतां प्राप्य श्रीभिर्गोकरवज्जितः सेवतो वर्षपूगान् मे पूर्वश्या अधरासवं न तृप्त्यत्यात्मभूकामः वह्निराहुतिर्यथा पुंसल्यापहृतं चित्तं कोन्मन्यो मोचितुं प्रभुः आत्मा रामेश्वरमृते भगवन्तं मधोक्षजं बोधितस्यापि दिव्या मे सूक्तवाक्येन दुर्मतेः मनोगतो महामोहः नापयात्यजिदात्मनः किमेतया नोपकृतं रज्ज्वा वा सर्पचेतसः रज्जुस्वरूपा विदुषः योऽहं यद् अजितेन्द्रियः वायं मलीमसक्कायः दौर्गन्ध्याध्यात्मको शुचिः स्वगुणा सौमनस्याद्या यद्यासो विद्यया कृतः पित्रा किं स्वं नु भार्यायाः स्वामिनोऽग्ने श्वगृद्रयोः किमात्मनः किं सुहृदाम् इति यो नावसीयते तस्मिन् कलेवरे मेध्ये तुच्छनिष्ठे विषज्जते अहो सुभद्रं सुरसं सुस्मितं च मुखं श्रियः त्वन्मास हृदिरत्नायु मेदो मज्जास्ति संहतो निन्मूत्रपूये रमतां कृमीणां कियदन्तरम् अथापि न उपसज्जेत स्त्रीषु स्त्रैणेषु चार्तवित् विषयेन्द्रिय संयोगात् मनः शुभ्यति नान्यथा अदृष्टादश्रुताद् भावात् न भाव उपजायते असंप्रयुञ्जत प्राणान् शाम्यति स्तिमितं मनः तस्मात् संगो न कर्तव्यः स्त्रीषु स्त्रैणेषु च इन्द्रियैः विदुषां चाप्यविश्रब्धः षड्वर्गः किमु मादृशाम् श्रीभगवानुवाच एवं प्रगायन् नृपदेवदेवः स ऊर्वशी लोकमथो विहाय आत्मानमात्मन्यवगम्य मां वै उपारमज्ञानविदूतमोहः ततो दुःसङ्गमुत्सृज्य तत्सु सज्जेत बुद्धिमान् सन्तयेतस्य चिद्दन्ति मनोव्यासङ्गमुक्तिभिः सन्तोऽनपेक्षामच्चित्ताः
प्रशान्ताः समदर्शिनः निर्ममा निरहङ्कार निर्द्वन्द्वा निष्परिग्रहाः तेषु नित्यं महाभागेषु मत्कथाः सम्भवन्ति हितानॄणां जुषदां प्रपुनन्त्यघम् ताये शृण्वन्ति गायन्ति अनुबोधन्ति चादृताः मत्परा श्रद्धधानाश्च भक्तिं विन्दन्ति ते भगे भक्तिं लब्धवतः साधोः किमन्यत् अवशिष्यते मयि अनन्तगुणे ब्रह्मणि आनन्दानुभवात्मनि यतोपश्रयमानस्य भगवन्तं विभावसुं शीतं भयं ततोऽप्येति साधून् संसेवतस्तथा निमज्जोन्मज्जतां घोरे भवाब्दौ परमायनं सन्तो ब्रह्मविदः शान्ता नौदिडे वाप्तु मज्जताम् अन्नं हि प्राणिनां प्राण आर्तानां शरणं त्वहं धर्मो वित्तं नृणां प्रेत्य सन्तोर्वाप्यतोरणं सन्तो दिशन्ति चक्षुंषि बहिरर्कः समुत्थितः देवता बान्धवा सन्तः सन्त आत्माहमेव च वैतसेनस्ततोऽप्येवम् उर्वश्यालोकनिस्पृगः मुक्तसङ्गो महीमेताम् आत्मा रामश्चचारः इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायाम् एकादश स्कन्धे षड्विंशोऽध्यायः। श्री अरगे नमः, श्री अरगे नमः, श्री अरगे नमः। गोपिका जीवनस्मरणं गोविन्द गोविन्द। प्रेमिकेन्द्र सद्गुरुनाथ महाराज की जय।